प्रथम तीर्थंकर श्री आदिनाथ जिनाय नमः। भक्तामर प्रणते मौलिमणि प्रभाळं मुद्योतिकं दलित पापतमो वितानं सम्यक् प्रणम्य जिनपादयुगं युगादा बलम्बनं भवजले पततां जनानाम्। ॐ ह्रीं अर्हं नमो अरिहन्ताणां नमो जिनानां रां ह्रीं रूं रों रः असियाउसा अप्रतिचक्रे फट् विचक्राय द्रौं द्रौं नमः स्वाहा। ॐ रां ह्रीं रूं श्रीं क्लीं ब्लूं क्रों ॐ ह्रीं नमः स्वाहा। ॐ ह्रीं विश्वविघ्नहराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। यः संसुतः सकलवाङ्मय तत्त्वबोध दुद्भूते बोधे पटुभिः सुरलोकनाथ श्रोत्रै जगत्रितै चेत्हरै रुदारैः स्तुषे किलाहमपि तं प्रथमं जिनेन्द्रम्। ॐ ह्रीं अर्हं नमो ओहि जिनानां द्रौं द्रौं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ब्लूं नमः सकलार्थसिद्धानम्। ॐ ह्रीं नानामर संस्तुताय सकलरोगहराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समोद्यत मतिर्विगतत्रपो बालं विहाय जलसंसितमिन्दुबिम्बे मन्यः क इच्छति जनः सहसा ग्रहीतुम्। ॐ ह्रीं अर्हं नमो परमो हि जिनानां ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं सिद्धेभ्यो बुद्धेभ्यो सर्वसिद्धिदायकेभ्यः नमः स्वाहा। ॐ नमो भगवते परमतत्त्वार्थ भावकार्य सिद्धि रां ह्रीं रूं रः असरूपाय नमः। ॐ ह्रीं मत्यादिसुज्ञानप्रकाशनाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सूर्यगुरुप्रतिमोऽपि बोध। कल्पान्त काले पवनोदतनक्रचक्रं भुवातरे तुमलमम्बु निधिं भुजाभ्याम्। ॐ ऐं ऐं अरहं नमो सवोहि जिनानं रों रों नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं जलयात्रा यलदेवताभ्यो नमः स्वाहा। ॐ ह्रीं नानादुःखसमुद्रतारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्ता प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभेति किं निजशिशोः परिपालनार्थम्। ॐ ह्रीं अरहं नमो अनन्तो हि जिनानं रों रों नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं क्रों सर्वसङ्कटनिवारणेभ्यः सुपार्श्वयक्षो यक्षेभ्यो नमो नमः स्वाहा। ॐ ह्रीं सकलकार्यसिद्धिकराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्ता प्रीतात्मवीर्यमविचार्य मृगो मृगेन्द्रं नापेति किं निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम तत्भक्तिरेव मुकुरे कुरुते बलानां यत्कोकिलः किल मदौ मधुरं विरोति तच्चाम्रचारुकलिका निकरैकहेतु। ॐ ह्रीं अरहं नमो कोठबुद्धीनं रों रों नमः स्वाहा। ॐ ह्रीं श्रां श्रीं श्रूं स्रः हं सं थ थ थ ठः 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 सरस्वती भगवती विद्याप्रसादं कुरु कुरु नमः स्वाहा। ॐ ह्रीं याचितार्थप्रतिपादनशक्तिसहिताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। त्वत्संस्तुवेन भवो सन्तति सन्निबद्धं पापं क्षणाक्षयमुपैति शरीरभारम् आक्रान्ते लोकमलिनीलिमशेषिमासु सूर्यांशुमिन्नमे शार्वरमन्धकारम्। ॐ ह्रीं अरहं नमो बीजबुद्धीनं ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं हं सं श्रां श्रीं क्रों क्लीं सर्वदुरितसङ्कट क्षुद्रोपद्रव कष्टनिवारणं कुरु कुरु नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं नमः। ॐ ह्रीं सकलपाप कुष्ठनिवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। मद्वेति नाथ तव संस्तोवनं मयेद मरभ्यते तनुधियापि तव प्रभाव चितो हरेष्यति सतां नलनीदलेषु मुक्ताफलद्युतिमुपैति ननो देवेन्दुः। ॐ ह्रीं अरहं नमो अरिहन्ताणं नमो पादानुसारिणं ज्रों ज्रों नमः स्वाहा। ॐ रां ह्रीं ह्रूं ह्रौं रः असि आउसा अप्रतिचक्रे फट् विचक्राय ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं लक्ष्मण रामचन्द्र देवे नमः स्वाहा। ॐ ह्रीं अनेक संकट संसार दुःख निवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। अस्तं तवस्तवनमस्त समस्त दोषं तत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैवे पद्माकरेषु जलजानि विकासभाञ्जे। ॐ ह्रीं अरहं नमो अरिहन्ताणं नमो संभिन्नसोदाराणं ज्रों ज्रों नमः स्वाहा। रां ह्रीं ह्रूं ह्रौं रः फट् स्वाहा। ॐ हृदये नमः। ॐ ह्रीं श्रीं ज्रीं रः रः हं हः नमः स्वाहा। ॐ नमो भगवते जय यक्षाय ह्रीं ह्रूं नमः स्वाहा। ॐ ह्रीं सकलमनोवाञ्छित फलदात्रे क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। नात्यद्भुतं भुवनभूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्ता तुल्या भवन्ति भवतो ननु तेन किं वा भूतार्षितं ययः नात्मशमं करोति। ॐ ह्रीं अरहं नमो स्वयं बुद्धीनं ज्रों ज्रों नमः स्वाहा। ॐ रां ह्रीं ह्रौं रः स्रां श्रीं श्रूं स्रः सिद्ध बुद्ध क्रथातो भव भव वषट् सम्पूर्ण नमः स्वाहा। ॐ ह्रीं अरहं नमो शत्रुविनाशनाय जय पराजय उपसर्गहराय नमः। ॐ ह्रीं अर्हज्जिन स्मरणजिन सम्भूताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। दृष्ट्वा भवन्तमनिमेष विलोकने ननत्रितोषमुपयाति जनस्य चक्षु पीत्वा पयः शशिकरा दुतिदोग्धसिन्धो क्षारं जलं जलनिधि रसितुं कायेच्छे। ॐ ह्रीं अरहं नमो पत्तेयबुद्धीनं ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं श्रां श्रीं कुमतिनिवारिण्ये महामायायै नमः स्वाहा। ॐ नमो भगवते प्रसिद्धरूपाय भक्तियुक्ताय सां सीं सौं रां ह्रीं रों क्रों ज्रों नमः। ॐ ह्रीं सकलतुष्टिपुष्टिकराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। यः शान्तरागरुचुभिः परमाणुभिः निर्मापितस्त्रिभुवनैकललामभो तावन्त एव खलु ते प्रणवः पृथिव्यां यत्ते समानमपरं नहि रूपमस्ति। ॐ ह्रीं अरहं नमो बोहि बुद्धीनं ज्रों ज्रों नमः स्वाहा। ॐ आं आं अं अह सर्वराजा प्रजा मोहिनी सर्वजनवश्यं कुरु कुरु नमः स्वाहा। ॐ नमो भगवते अतुलबलपराक्रमाय आदीश्वरयक्षाधीष्टाय रां ह्रीं नमः। ॐ ह्रीं श्रीं क्लीं निजधर्मचिताय द्रों क्रों रं ह्रीं नमः। ॐ ह्रीं श्रीं नमो अनुदिनं मनुजस्वयान् समिष्याय जामि श्रुतजलानि स्वपश्चाधनैकै श्रीदेवापरपादितानि नादकानान् देवकै जीवालघुमुमन सुखास्तान बोधिताय बुधादानम्। ॐ ह्रीं वाञ्छितरूपफलशक्तये क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। वक्त्रं क्वते सुरेनरोरगनेत्रः निशेष निर्जित जगत्त्रितयोपमान बिम्बं कलङ्कमलिनं त्वनिशाकरस्य यद्वासरे भवति पाण्डुपलासे कल्पम्। ॐ ह्रीं अरहं नमो ऋजुमदीनं ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं श्रीं हंसः रों रां ह्रीं द्रां ह्रीं द्रों द्रा मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। ॐ भाना अष्टसिद्धि क्रों रों हमलवर्युं युक्ताय नमः। ॐ नमो भगवते सौभाग्यरूपाय ह्रीं नमः। ॐ ह्रीं लक्ष्मीसुखविधायकाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। संपूर्ण मंडल शशांक कला कलाप शुभ्राकुलास्त्रिभुवनं तव लङ्घयन्ति ईशन श्रितास्त्रिजगदीश्वर नाथमेकं कष्टान्निवारयति सञ्चरितो यथेष्टम्। ॐ ह्रीं अरहं नमो व्यूलमुदीनं ज्रौं ज्रौं नमः स्वाहा। ॐ ह्रीं नमो भगवती गुणवती महामानसी नमः स्वाहा। ॐ ह्रीं भूतप्रेतादिभयनिवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। चित्रं किमत्र यदि ते त्रिदशाङ्गनाग नितं मनागपि मनो न विकारमार्ग कल्पान्ते काले मरुता चलिता चलेन किं मन्दरात्रिशिखिरं चलितं कदाचित्। ॐ ह्रीं अरहं नमो दशपूवीनं ज्रौं ज्रौं नमः स्वाहा। ॐ नमो अचिन्त्यबलपराक्रमाय सर्वार्थकामरूपाय रां ह्रीं क्रों श्रीं नमः। ॐ नमो भगवती गुणवती सुसीमा पृथ्वी वज्रशृङ्खला मानसी महामानसी स्वाहा। ॐ प्रतिचक्राय ह्रीं नमः। ॐ ह्रीं मेरुवन्मनोबलकरणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। निर्धूमवर्तिरपवर्जिततैलपूरा कृष्णं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातो मरुतां चलिता चलानां दीपो परश्वमशिनाथ जगत्प्रकाशः। ॐ ह्रीं अरहं नमो चौदशपूवीनं ज्रौं ज्रौं नमः स्वाहा। ॐ नमः सुमङ्गला सुसीमा नामदेवी सर्वसमितार्थ वज्रसङ्कलां कुरु कुरु नमः स्वाहा। ॐ ह्रीं जयाय नमः। ॐ श्रीं विजयाय नमः। ॐ क्लीं अपराजिताय नमः। ॐ ग्लौं मणिभद्राय नमः। ॐ ह्रीं त्रैलोक्यलोकवशङ्कराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। नस्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति नम्भोधरोदरनिरोध महाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके। ॐ ह्रीं अरहं नमो अष्टाङ्गमहानिमित्त कुशलानं ज्रौं ज्रौं नमः स्वाहा। ॐ नमो। नमिऊन अट्टे मट्टे क्षुद्रविघट्टे क्षुद्रपीडां जठरपीडां भञ्जय भञ्जय सर्वपीडां सर्वरोगनिवारणं कुरु कुरु नमः स्वाहा। ॐ नमो अजितशत्रु पराजयं कुरु कुरु स्वाहा। ॐ ह्रीं पापान्धकारनिवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुपदेन सिनबारिदानं विभ्राजते तव मुखाब्जे मनल्पकान्ति विद्योतयज्जगत्पूर्विशशाङ्कबिम्बम्। ॐ ह्रीं अरहं नमो व्यूढैपत्तानं द्रों द्रों नमः स्वाहा। ॐ नमो भगवते जय विजय मोहय मोहय स्तंभय स्तंभय स्वाहा। ॐ नमो शास्त्रज्ञानबोधनाय परमर्धिप्राप्तिजयङ्कराय रां ह्रीं क्रों श्रीं नमः। ॐ नमो भगवते शयुसैन्यनिवारणाय यं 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 क्षुरविध्वंसनाय नमः क्लीं ब्रं रः नमः। ॐ ह्रीं चन्द्रवत्सर्वलोकोद्योतनकराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। किं सर्वरेषु शशिनानि बेवश्वता युष्मन्मुखेन्दुदलितेषु तमाशुना निष्पन्निशालिवनिशालिनि जीवलोके कार्यं कियज्जलधरै जलभारिणं। ॐ ह्रीं अरहं नमो विज्जाहराणं ज्रों ज्रों नमः स्वाहा। ॐ रां ह्रीं ह्रूं रः यक्ष ह्रीं वषट् नमः स्वाहा। ॐ ह्रीं सकलकालुष्यदोषनिवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। ज्ञानं यथा त्वयि विभाति कृतावकाशम् एवं तथा हरिहरा दिशु नायकेषु तेजोस्फुरन्मणिषु याति यथा महत्त्वं नैवं तु काचिशकले किरणाकुले। ॐ ह्रीं अरहं नमो चारणाणं ज्रों ज्रों नमः स्वाहा। ॐ श्रां श्रीं श्रूं स्रः शत्रुभयनिवारणाय ठः ठः नमः स्वाहा। ॐ नमो भगवते पुत्रार्थ सर्व सौख्यं कुरु कुरु स्वाहा। ह्रीं नमः। ॐ ह्रीं केवलज्ञानप्रकाशित लोकालोकस्वरूपाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। मन्ये वरं हरिहरादेव दृष्टा दृष्टेषु एषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनो हरति नाथ भवान्तरेति। ॐ ह्रीं अरहं नमो फण्डसमणानं ज्रों ज्रों नमः स्वाहा। ॐ नमः मणिभद्रजय विजय अपराजिते सर्वसौभाग्यं सर्वसौख्यं कुरु कुरु स्वाहा। ॐ नमो भगवते शत्रुभयनिवारणाय नमः स्वाहा। ॐ ह्रीं सर्वदोषहर शुभदर्शनाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। स्त्रीणां शतानि शतशो जनयन्ति पुत्रा नानाश्रुतं तदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदं सुजालम्। ॐ ह्रीं अरहं नमो आकाशगामिनं ज्रों ज्रों नमः स्वाहा। ॐ नमो श्रीवीरेहिं जृम्भय जृम्भय मोहय मोहय स्तम्भय स्तम्भय अवधारणं कुरु कुरु स्वाहा। ॐ ह्रीं अद्भुतगुणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभनाथजिनाय अर्घ्यं निरूपामिति स्वाहा। त्वमामनन्ति मुनयः परमं पुमांसं मदेतवर्णममलं तमसाः पुरोस्तात् त्वमेव सम्यगुपलप जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था। ॐ ह्रीं अरहं नमो आसीविषाणं ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं सर्वसिद्धाय श्रीं नमः। ॐ नमो भगवती जयावती मम संहितार्थ मोक्षसौख्यं कुरु कुरु स्वाहा। ॐ ह्रीं सहस्रनामाधीश्वराय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। त्वमभयं विभुमचिन्तमसङ्खमात्रं ब्रह्मणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं वेदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। ॐ ह्रीं अरहं नमो दिट्टिविषाणं ज्रों ज्रों नमः स्वाहा। ॐ रां ह्रीं ह्रूं व्रौं ब्रः असि आउसा नमः स्वाहा। ॐ नमो भगवते वड्डमानसामिस्स सर्वसमिहितं कुरु कुरु स्वाहा। स्थावरजङ्गम वायकृतिमं सकलविषं यद्भक्ते अप्रणमिताय ये दृष्टि विषपाणमुनिन्ते वड्डमानस्वामी सर्वहितं कुरु कुरु स्वाहा। ह्रीं क्लीं सौं नमः। ॐ ह्रीं मनोवाञ्छितफलदायकाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। बुद्धस्तुमेव विबुधार्चित बोधिबोध त्वं शङ्करोऽसि भुवनत्रयशङ्करात्मा धातासि धीरशिवमार्ग विधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। ॐ ह्रीं अरहं नमो उग्रतमानं ह्रौं ह्रौं नमः स्वाहा। ॐ रां ह्रीं ह्रौं रः असि आउसा द्रौं द्रौं नमः स्वाहा। ॐ ह्रीं षड्दर्शनपारङ्गताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। तुभ्यं नमस्त्रिभुवनातिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्त्रिजगतः परमेश्वराय तुभ्यं नमो जिन भवोदधिशोषणाय। ॐ ह्रीं अरहं नमो दित्ततवाणं ह्रौं ह्रौं नमः स्वाहा। ॐ नमो ॐ ह्रीं श्रीं क्लीं हूं हूं परजनशान्ति व्यवहारे जयं कुरु कुरु स्वाहा। ॐ ह्रीं नानादुःखविलीनाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। कुपेष्मयोऽत्र यदि नाम गुणैर्शेषैः त्वं संसृतो निरवकाशतया मुनीश दोषैरूपाते विविधाश्रय जाते गर्वैः स्वप्नान्तरेऽपि न कदाचिदपेक्षितोऽसि। ॐ ह्रीं अरहं नमो तत्ततवाणं ह्रौं ह्रौं नमः स्वाहा। ॐ नमो भगवते सर्वार्थसिद्धाय सुखाय ह्रीं श्रीं नमः। ॐ नमो चक्रेश्वरी देवी चक्रधारिणी चक्रेण अनुकूलं साधय साधय शत्रून् उन्मूलय उन्मूलय घे घे स्वाहा। ॐ ह्रीं सकलदोषनिर्मुक्ताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। उच्चैर्शोकतरुसंसृतमुन्मयोप मभातिरोपममलं भवतो नितान्तं स्पष्टोल्लसत् किरणमस्तितमोवितानं बिम्बं रवेरिव पयोधरपार्श्ववर्ति। ॐ ह्रीं अर्हं नमो महातवानं ह्रों ह्रों नमः स्वाहा। ॐ ह्रीं नमो भगवते जय विजय जृम्भय जृम्भय मोहय मोहय सर्वसिद्ध सौभाग्य संपत्ति सौख्यं कुरु कुरु स्वाहा। ॐ ह्रीं अशोकतरुविराजमानाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। सिंहासने मणिमयोखे शिखाभिचेत् विभ्राजते तव वपुः कनकापदात् बिम्बं व्यपियलसुधंसुलता पितानं तुङ्गोदयात्रिशिरशिव सह शिरसे। ॐ ह्रीं अर्हं नमो घोरतवाणं ह्रों ह्रों नमः स्वाहा। ॐ नमो नमिऊनपासं विसहर पुल्लिङ्गमन्तो विसहरनामरकारमन्तो सर्वसिद्धिमिहे इह समरन्ताणं मन्ये जागै कपतुमुच्चं सर्वसिद्धिः। ॐ नमः स्वाहा। ॐ ह्रीं मणिमुक्ताखचितसिंहासनप्रातिहार्ययुक्ताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। कुन्दावदाते चले चामरे चारुशो विभ्राजते तव वपुः कलधौते कान्तं उद्धच्छशाङ्के शुचिनिर्झर बारिधार मुच्चेष्टितं सुरगिरि त्रिविशाते कौम्भम्। ॐ ह्रीं अर्हं नमो घोरगुणाणं जों ह्रों नमः स्वाहा। ॐ नमो अट्टे मट्टे क्षुद्रविघट्टे क्षुद्रान् स्तम्भय स्तम्भय रक्षां कुरु कुरु स्वाहा। ॐ ह्रीं श्री पार्श्वनाथाय ह्रीं धरणेन्द्र पद्मावती सहिताय। ॐ ह्रीं चतुष्षष्टि चामरप्रातिहार्ययुक्ताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थितपानुकरप्रतापं मुक्ताफलाप्रकरजालबिभ्रतशोभं प्रख्यापयात्रिजगतः परमेश्वरात्। ॐ ह्रीं अर्हं नमो घोरगुणपक्कमाणं ज्रों ज्रों नमः स्वाहा। ॐ उपसर्गहरं पासं पासं मन्दामीकं मगणमुक्कं विसहरविसं निर्नासीनं मङ्गलकल्याण आवासं। ॐ ह्रीं नमः स्वाहा। ॐ ह्रीं क्षत्रत्रय प्रातिहार्ययुक्ताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। गंभीरतार रव पूरित दिग्विभाग त्रिलोके लोके शुभे संगम भूति दक्षा सधर्म राजे जय घोष घोषिकासन दुन्दुभिर्ध्वनति ते यशः प्रवादे। ॐ ह्रीं अरहं नमो घोरगुणबम्बचारिणं ज्रों ज्रों नमः स्वाहा। ॐ नमो रां ह्रीं ह्रूं ह्रौं ह्रः सर्वदोषनिवारणं कुरु कुरु स्वाहा। सर्वसिद्धिं वृद्धिं वाञ्छां पूर्ण कुरु कुरु स्वाहा। ॐ ह्रीं त्रैलोक्याधिपते क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। मंदारे सुंदर नमेरु सुपारिजात संतान काति कुसुमोत्तर वृष्टिरोध गंधोदे बिंदु सुवे मंदे मरोत्प्रपाता दिव्यादिवाह पतति ते वचेषां ततेर्। ॐ ह्रीं अरहं नमो आमोसैपत्तानं ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं ब्लूं ध्यानसिद्धि परमयोगीश्वराय नमो नमः स्वाहा। ॐ ह्रीं समस्तपुष्पजातिवृष्टिप्रातिहार्याय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। शुम्भत्पिर्भावलय भूरि विभाविभोस्ते लोकत्रये दुतिमातां दुतिमाक्षिपन्ति पृथग्दिवाकर निरन्तर भोरे संख्या दीप्त्या जयत्यपि निशामपि सौम्य सौम्या। ॐ ह्रीं अरहं नमो खिल्लोसैपत्तानं ज्रों ज्रों नमः स्वाहा। ॐ नमो ह्रीं श्रीं क्लीं ऐं ह्रौं पद्मावत्ते देव्यै नमो नमः स्वाहा। ॐ पचयम रां ह्रीं नमः। ॐ ह्रीं कोटिभास्कर प्रभामण्डितभामण्डलप्रातिहार्याय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। स्वर्गापवर्ग गम मार्ग विमार्गणेष्ठा सद्धर्म तत्र कथनैक पटोस्त्रिलोक। दिव्याध्वनिर्भवति ते विशितार्थ सर्व भाषा स्वभाव परिणाम गुणै प्रियोजः। ॐ ह्रीं अर्हं नमो जल्लो सही पत्ताणं ज्रों ज्रों नमः स्वाहा। ॐ नमो जय विजय अपराजिते महालक्ष्मी अमृतवर्षिणी अमृतस्राविणी अमृतं भव भव वषट् सुधाये स्वाहा। ॐ नमो गजगमने सर्वकल्याणमूर्तये रक्ष नमः स्वाहा। ॐ ह्रीं जलधरपटलगर्जित सर्वभाषात्मक योजनप्रमाणा दिव्यध्वनि प्रातिहार्याय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। उन्नेत्र हेम नव पंकजे पुंजे कांति पर्युल्लसन्नख मयोख शिखा विराम पादौ पदानि तव यत्रिजिनेन्द्र दत्ता पद्मानि तत्र विबुधा परिकल्पयन्ति। ॐ ह्रीं अर्हं नमो विपो सही पत्ताणं ज्रों ज्रों नमः स्वाहा। ॐ ह्रीं श्रीं कलिकुण्डदण्डस्वामिन् आगच्छ आगच्छ आत्ममन्त्रान् आकर्षय आकर्षय आत्ममन्त्रान् रक्ष रक्ष परमन्त्रान् छिन्द छिन्द मम समिहितं कुरु कुरु स्वाहा। ॐ ह्रीं पादन्यासे पद्मश्रीयुक्ताय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। इत्थं यथा तव विभूतिरभोजिने धर्मोपदेशं विधौ न तथा परस्य यादृक्प्रभा तिन्कृतः प्रहतान्धिकारा तद्रकृतो ग्रहगणस्य विकासिनोऽपि। ॐ ह्रीं अर्हं नमो सौहो सही पत्ताणं ज्रों ज्रों नमः स्वाहा। ॐ नमो भगवते अप्रतिचक्रे ऐं क्लीं ब्लूं ॐ ह्रीं मनोवाञ्छितसिद्धये नमो नमः। अप्रतिचक्रे ह्रीं ठः ठः स्वाहा। ॐ ह्रीं धर्मोपदेशसमये समवशरणादि लक्ष्मीविभूतिविराजमानाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। च्युतन् मदाविल विलोल कपोल मोल मत्ता भ्रमत् भ्रमरनादि बिभ्रते कोपम् ऐरावता भमिभमोदते मापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। ॐ ह्रीं अर्हं नमो मनबलीनं ज्रों ज्रों नमः स्वाहा। ॐ अष्टमहानाग कुलोच्चाटिनी कालदृष्टमृतकोत्थापिनी परमन्त्रप्रणाशिनी देवी शासनदेवते ह्रीं नमो नमः स्वाहा। ॐ ह्रीं शत्रुविजयरणाग्रे ग्रां ग्रीं ग्रों ग्रह ह्रीं नमो नमः स्वाहा। ॐ ह्रीं हत्यादिगर्वदुर्धरभयनिवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। भिन्नेभि कुम्भगलितोज्ज्वले शोणिताक् मुक्ता फलप्रकरभूषित भूमिभागा बद्धाक्रमहाकृमिगतं हरिणादिपोऽपि नक्रामतिक्रमयोगाच संश्रितं ते। ॐ ह्रीं अरहं नमो वचबलीनं रों रों नमः स्वाहा। ॐ नमो एषु वृत्तेषु दत्तेनु वर्धमान तव भयहरं वृत्तिवर्णायेषु मन्त्रः पुनः पुनः स्मर्तव्या अतो न परमन्त्रनिवेदनाय नमः स्वाहा। ॐ नमो भगवते भयविध्वंस रां ह्रीं ह्रौं श्रौं श्रीं नमः। ॐ ह्रीं युगादिदेव नाम प्रसादात् केशरी भयविनाशकाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। कल्पान्ते काले पवनोदते वह्निकल्पं दावानलं ज्वलिते मोज्ज्वलमोत्स्फुलिङ्गं विश्वं जिघत्सुमेव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत् शेषम्। ॐ ह्रीं अरहं नमो कायबलीनं ह्रौं ह्रौं नमः स्वाहा। ॐ ह्रीं श्रीं क्लीं रां ह्रीं अग्निमुपशमनं शान्तिं कुरु कुरु स्वाहा। ॐ सौं ह्रीं क्रों ग्लौं ग्लौं सुन्दरपाय नमः। ॐ ह्रीं संसाराग्नितापनिवारणाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। रक्ते क्षणं शमते कोकिलकण्ठनीलं क्रोधोत्थितं फणिनिमोत्फलमापतन्तं नक्रामते क्रमयोगेण निरस्तसङ्कल्पं नागतमनि हृदयस्य पुंसः। ॐ ह्रीं अरहं नमो क्षीरसमीनं ज्रों ज्रों नमः स्वाहा। ॐ नमो श्रां श्रीं श्रूं स्रौं स्रः जलदेवी कमले पद्मरदनिवासिनी पद्मोपरि संस्थिते सिद्धिं देहि मनोवाञ्छितं कुरु कुरु स्वाहा। ॐ ह्रीं आदिदेवाय ह्रीं नमः। नमः। ॐ ह्रीं त्वन्नामनागदमणि शक्ति सम्पन्नाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। बलगतुरंगे गजे गर्जित भीमनादौ मजौ बलं बलवतामपि भोपते उद्धदिवाकरमयोके शिखापवेतं त्वत्कीर्तिनाथं दिवाशुभिदामुपैति। ॐ ह्रीं अरहं नमो सप्पी सवीनं ज्रों ज्रों नमः स्वाहा। ॐ नमो नमिऊन विषधर विष प्रणाशन रोग शोक दोषग्रह कप्पदुमच्च जागै सुहा नाम ग्रहण सकल सूरदे ॐ नमः स्वाहा। ॐ ह्रीं श्रीं बलपराक्रमाय नमः स्वाहा। ॐ ह्रीं संग्राममध्ये क्षेमङ्कराय केशरी भयविनाशकाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनाय अर्घ्यं निरूपामिति स्वाहा। कुन्ताग्रभिन्ने गजे शोणितवारिवाह विगावतारे तरिणातु योधभेदे युद्धे जयं विजिते दुर्जय जय पक्षास्त्वत्पादे पङ्कज वनाश्रयणो लभन्ते। ॐ ह्रीं अरहं नमो महुरसवीनं ह्रों ह्रों नमः स्वाहा। ॐ नमो चक्रेश्वरी देवी चक्रधारिणी जिनशासनसेवाकारिणी क्षुद्रोपद्रवविनाशिनी धर्मशान्तिकारिणी नमः शान्तिं कुरु कुरु स्वाहा। ह्रीं श्रीं नमः। ॐ ह्रीं वनगजादिभयनिवारणाय क्लीं महाबीजाक्षरसहिताय श्रीऋषभजिनेन्द्राय अर्घ्यं निरूपामिति स्वाहा। अम्भौ निधौ क्षुभिते भीषण नात्र पाठीन पीठ भय डोलवड़ वाग वाग रंग तरंग शिखिरास्थित यान पात्राशं विहाय भवतः स्मरणात्सृजन्ते। ॐ ह्रीं अरहं नमो आमी सवीनं ज्रों ज्रों नमः स्वाहा। ॐ नमो रावणाय विभीषणाय कुंभकर्णाय लंकाधिपतये महाबलपराक्रमाय मनश्चिन्तितं कुरु कुरु स्वाहा। ॐ ह्रीं संसाराब्धितारणाय क्लीं महाबीजाक्षरसहिताय श्रीऋषभजिनेन्द्राय अर्घ्यं निरूपामिति स्वाहा। उद्भूत भीषण जलोदर भारे भोगा सुचां दशा मुपगताश्युत जीविताशा त्वत्पादे पंकजे रजो मृत देखते देहा मर्त्या भवन्ति मकराध्वज तुल्य रूपा। ॐ नमो किन्नमहाणसाणं। ह्रों ह्रों नमः स्वाहा। ॐ नमो भगवती क्षुद्रोपद्रवशान्तिकारिणी रोगकष्टज्वरोपशमनं शान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं भगवते भयभीषणहराय नमः। ॐ ह्रीं दाहतापजलोदराष्टादश कुष्ठसन्निपातादिरोगहराय क्लीं महाबीजाक्षरसहिताय श्रीऋषभजिनेन्द्राय अर्घ्यं निरुपामिति स्वाहा। आपादे कण्ठे मुरुशृङ्खलवेष्टिता गडं ब्रह्मणिगड कोटिनिकृष्टे जङ्गा त्वन्नामे मन्त्रे मनीषं मनुजः स्मरन्तः सद्या सोऽयं विगतबन्धभया भवन्ति। ॐ ह्रीं अर्हं नमो वड्डमाणं ज्रों ज्रों नमः स्वाहा। ॐ नमो रां ह्रीं श्रीं रों रों रः ठः ठः जः जः क्षां क्षीं क्षूं क्षः क्षय स्वाहा। ॐ ह्रीं नानाविधकठिनबन्धनदूरकरणाय क्लीं बीजाक्षरसहिताय श्रीऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। मत्तदुपेन्द्र मृगराजे दवान लाहि संग्रामे भारते महोद बन्धनोतं तस्याशुनाशिमुपयाति वयं देवे यस्तावकं स्तौमि मम मतिमान् देवे। ॐ ह्रीं अर्हं नमो लोए सौवसिद्धाय गणानं वड्डमाणानं ज्रों ज्रों नमः स्वाहा। ॐ नमो रां ह्रीं रूं रः यः क्षः श्रीं ह्रीं फट् स्वाहा। ॐ नमो भगवते उन्मत्तभयहराय नमः। ॐ ह्रीं बहुविधविघ्नविनाशनाय क्लीं महाबीजाक्षरसहिताय श्री हृदयस्थिताय श्री ऋषभजिनाय अर्घ्यं निरुपामिति स्वाहा। स्त्रोसृजं तव जिनेन्द्र गुणैर्निबाधं भक्त्या मया विविधे वर्णे विचित्रे पुष्पं दत्ते जनोऽयय कण्ठे गतामजस्रं सम्माने तुङ्गे मौसा समुपैति लक्ष्मी। ॐ ह्रीं अर्हं नमो सव्वसाहुनं ॐ नमो भयवदो महति महावीर वड्डमाणानं बुद्धिऋषीणां द्रों द्रों नमः स्वाहा। ॐ रां ह्रीं ब्रूं रौं रः असि आउसा द्रों द्रों नमः स्वाहा। ॐ नमो ब्रह्मचारिणे अट्टारहसहस्रशीलग रतधारिणे नमः स्वाहा। ॐ ह्रीं लक्ष्मीप्राप्ते नमः। ॐ ह्रीं सकलकार्यसाधनसमर्थाय क्लीं महाबीजाक्षरसहिताय हृदयस्थिताय श्रीऋषभजिनेन्द्राय अर्घ्यं निरुपामिति स्वाहा। ॐ ह्रीं श्रीं। क्लीं ऐं नमः। श्री वृषभ तीर्थंकराय नमः। सकल सौख कराय नमः स्वाहा। इति श्री मानतुंगाचार्य विरचितं भक्तांबर स्तोत्रं समाप्तम्।